लंबोदरं शूर्पकर्णकं रक्तवासकं रक्तगन्धानुयुक्ताङ्गं रक्तपुरुषेषु भूरितं स्वभक्तानुकम्पिनं देवं जगत्कारणं एवं ध्यायतो नित्यं स योगिनो योगिनो वरः। नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमो अतुलभवोदराय एकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्ते नमो नमः। श्री गणपतये अतएव प्रत्यक्ष तत्त्वमसि त्वमेव केवलं भर्तासि त्वमेव केवलं भर्तासि त्वमेव केवलं भर्तासि त्वमेव केवलं भर्तिनं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमहम् अवभक्तारम् अवश्लोकारम् अवदातारम् अवनातारम् अवानुजानमशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्धातात् अवधरातात् सर्वतो मां पाहि पाहि समन्वितात् त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दादिव्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वज्ञगदिदं ततो जायते सर्वं जगदिदं त्वयैव तिष्ठति सर्वं जगदिदं त्वयि लभ्यते सर्वं जगदिदं त्वयि लभ्येति त्वं भूमिरापो नलो नीरो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारो निरोधितं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति तं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रः त्वं इन्द्रः त्वम् अग्निः त्वं वायुः त्वं सूर्यः त्वं चन्द्रमाः त्वं ब्रह्मपूर्वोत्तरः गणादिपूर्वमुच्चाय गणादि तदनन्तरम् अनुस्वारः अर्धैर्युलसितं तारेण रुद्धम् एतदर्थमनुसृतं गकारो पूर्वरूपम् अकारो मरणरूपम् अनुस्वारशान्तरूपम् बिन्दुरुत्तररूपम् नादसन्धानं सहिता सन्धिः शेषा गणेशविद्या गणपतिः विद्युर्गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः ॐ एकदन्ताय धीमहि वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं भुजधारिणं गदञ्च